मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते श्रीमहाविष्णुराजय प्रवर्तमहास्याद्यब्राह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बुद्वीपे भरतवर्षे भरतखण्डे अस्मिन् वर्तमानव्यावहारिकचान्द्रमाणेन श्रीक्रोधनामसंवत्सरे ದಕ್ಷಿಣಾಯ ವರ್ಷಋತು ಶ್ರಾವಣಮಸೆ ಶುಕ್ಲಪಕ್ಷೇ ತಿಥೌ ಶುಭ ಶುಭನಕ್ಷತ್ರೇ ಶುಭಯೋಗೇ ಶುಭಕರಣ ಏವಂಗನ ವಿಶೇಷನ ಶುಭದಿತೌ ಶ್ರೀಮಾನ್ ವೇಪಾಲ ವೇಪಗೋತ್ರ ಕಲ್ಯಾಣ ರೆಡ್ಡಿ ಕ್ಷೇಮ ಸ್ಥೈರ್ಯ ಧೈರ್ಯ ವಿಜಯ ವೀರ್ಯ ಅಭಯ ಆಯುರಾರೋಗ್ಯ ಐಶ್ವರ್ಯಾಭಿವೃದ್ಧರ್ಧನೆ ಸತ್ಸಂತಾನಸೌ ಸಕಲಶ್ರೇಯೋವಿ ವೃದ್ಧ್ಯರ್ಥ ಮನಸ್ಸಂಕಲ್ಪಲ್ ಮನಸ್ಸಂಕಲ್ಪ ಪ್ರೀತ್ಯರ್ಥಂ ಧರ್ಮಾರ್ಧ ಕಾ ಮೋಕ್ಷಚತುರ್ವಿಧ ಫಲಪುರುಷಾರ್ಥಸಿಧ್ಯರ್ಥಂ ಶ್ರೀ ಗುರು ದತ್ತಾತ್ರೇಯ ದೇವತಾ ಉದ್ದೇಶ್ಯ ಶ್ರೀ ಶ್ರೀ ಗುರು ದತ್ತಾತ್ರೇಯ ದೇವತಾ ಶ್ರೀಗುರುದೇಯದೇವತೀರ್ಥ ಶ್ರೀ ಗುರು ದತ್ತಾತ್ರೇಯ ಪಾರಾಯಣಂ ಕರಿಷ್ಯೆ ತದಂಗ ಗ್ರಂಥಪ ಕರಿಷ್ಯೆ अदो अदौ निर्विघ्नपरिसमाप्त्यर्थं श्रीमहागणाधिपतिपूजां करिष्ये श्रीदत्तात्रेय प्रातः स्मरणं प्रातः स्मरामि करुणावरणालयं तं श्रीदत्तमाता वरदं वरदण्डहस्तं सन्ततं निजार्ति समनं दमनं विनीत स्वान्तर्घातिकुलमलं विमलं प्रशान्तं प्रातर्भजामि भजधिष्ठवरप्रदन्तं दत्तं प्रसादसदनं नरहीरदन्तं कान्तं मुदात्रितरनयं भो सेतुं रुषस्य परमं जगदादिहेतुं प्रातर्नमामि प्रयतोऽनसूय पुत्रं स्वमित्रं नियमितोऽनसूय भूयां साप्तास्तामिहर्तबन्धुं कारुण्यसिन्धुं प्रणमामि भक्त्या लोकत्रयगुरोर्यस्तु श्लोकत्रयमिदं पठे श्रीदत्तात्रेयदेवस्य तस्य संसाराभिकुतः शीघ्रपरधारिणी श्रीदत्तात्रेयवज्रकवचं ऋषय ऊचुः कथं सङ्कल्पसिद्धिः स्वाद्वेदवयासकलौ युगे धर्मार्धकाममोक्षाणां साधनञीमुदाहृतं श्रीव्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं सङ्कल्पसाधनं सकृदुच्चारमात्रेण भोगमोक्षप्रदायकं गौरी शृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्बोजं शङ्करं प्राहपार्वती श्रीदेवी उवाच देवदेवमहादेव देव लोकशङ्करशङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्नश्च तन्त्रजालन्यनेकानि मया तत्तः श्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषणमहीतलम् इत्युदीरतमाकर्ण्य पार्वत्या परमेश्वर रेणा मृजु सन्तोषात् पार्वतीं प्रत्यभाषत मयेदानीं त्वया सार्धं वृषमारुह्य गम्यते इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करा ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन् क्वचित् विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहन्तु मायन्तां भिल्लं परुशुदारिणं वध्यमानं महाव्याघ्रं नखदंस्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकायसमायुतम् अप्रयत्नमनायास मकिन्नं सुखमास्थितं पलायन्तं मृगम् पश्चाद्व पश्चाद्व्याघ्रो भीत्या पलायितः एकदाश्चर्यमालोक्य पार्वती प्राहशङ्करं श्रीपार्वत्योवाच किमाश्चर्यं किमाश्चर्य मग्रश अग्रे शम्भो इत्युक्तः सततः शम्भुर्दृष्ट्वा प्राह पुराणवेत् श्रीशङ्करो वाच गौरी वक्ष्यामि ते चित्रमानज्ञानसगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्र चेत् मया सम्यक् समासेन वक्ष्यते शृणुपार्वती अयं दुराश्रवनामभिलः परमधार्मिका समित्कुशप्रसूनानि कन्दमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासता प्रिय पूर्वं मुनीन्द्रेभ्यः प्रयुज्यति न वाञ्छिति तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिना दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरं दत्तात्रेयस्मदृगामि चेतिहासं परीक्षितं तत्क्षणाति सोऽपि योगीन्द्रो दत्तात्रेय उपस्थितः तं दृष्ट्याश्चर्यतोषाभ्यां दलादलमहामुनि सम्पूज्याग्रे निषीदन्तं दत्तात्रेयमुवाच तं मयोप मयोपहूतः सम्प्राप्तो दत्तात्रेयमहामुनि स्मर्दुगामि त्वमित्येतत् किं वदन्तीं परीक्षितुं मयाद्य संसृतोऽसि त्वमपराधं क्षमस्व मे दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी अभक्त्वा नासु वा सियः सं यः स्मरेन्नामन्यधि तदानीं तमुपागत्य ददामि तदभीप्सितं दत्तात्रेयं मुनिं प्राह दलादनमुनीश्वरं यदिष्टं तत् वृणीश्वत्वं यत्प्राप्तोऽहं तया स्मृता दत्तात्रेयं मुनिं प्राह मा मया किमपि नोच्यते त्वच्चित्ते यत् तन्मे प्रयच्छ मुनिपुङ्गवा श्रीदत्तात्रेयो वाच ममास्ति वज्रकवचं गृहाणे त्ववदुन् त्ववदन्मुनिं दलादमुनिये मुनि स्ववज्रकवचं प्राह ऋषिश्चन्द्रपुरस्परं न्यासं ध्यानं फलं तत्र तत्र प्रयोजनमशेषतः अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्ठुप् छन्दः श्रीदत्तात्रेयो देवताद्रां देवताद्राम्बीजम् आं शक्तिः क्रीं कीलकम् ॐ आत्मने नमः ॐ द्रीं मनसे नमः ॐ आद्रीं श्रीं सौः ॐ हृदयाय नमः क्लां क्लीं क्लूं क्लैं क्लौं क्लः सर्वात्मने नमः श्रीदत्तात्रेयप्रसादसिद्ध्यते जपे विनियोगः करण्यासः ॐ द्रां अङ्गुष्ठाभ्यां नमः ॐ ध्रीं तर्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ द्रैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठिकाभ्यां नमः ॐ द्रं करतलकरपृष्ठाभ्यां नमः हृदयन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ ध्रूं शिखायैप वषट् ॐ द्रैं कवचाय हुं ॐ द्रौं नेत्रत्रयाय वौषट् ॐ द्रः अस्त्राय फट् सुरोमिति इति दिग्बन्धः अथ ध्यानम् जगदङ्कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिसाचवत् दत्तात्रेयो हरिसाक्षात् भुक्तिमुक्तिप्रदायका वाराणसी पुरस्नायी कोल्हापुरजपादरा माहुरीपुरभिक्षासि सह्यसायि दिगम्बर इन्द्रनीलसमाकारश्चन्द्रकान्तिसमद्युती वैडूर्यसदृशस्फूर्तिश्चलकिञ्चिजटाधरा स्निग्धावल्ययुक्ताक्षोत्यन्तनीलकीकनीका भ्रूक्ष भु, भुरक, श्मश्रुनीलाङ्क शशाङ्कसदृशासन हा। हासनिर्जितनीहारकण्ठनिर्जितकम्बुकः मांसलांशो दीर्घबाहुपाणिनिर्जितपल्लव विशालपीनवक्षाश्च ताम्रपानिर्धलोदर पृतुलश्रोणीललितो विशालजगनस्थल रम्भास्तम्भोपमनोरुर्जानुपूर्वैकजङ्गख गूढल्पः कूर्मपृष्ठोलसत्पादोपरिस्थल रक्तारविन्दसदृशरमणीयपदाधर चर्माम्बरधरो योगि स्मृत्युगामी क्षणे क्षणे ज्ञानोपदेशनिरतो विपद्धरणदीक्षिता सिद्धासनसमासीनरुजुकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयङ्कर बालोन्मत्तपि साचीभि क्वचिदुक्त परीक्षिता त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगः पूर्व सर्वकामदा भस्मो धूलितसर्वाङ्गो महापातकनाशन भुक्तिप्रदो मुक्तिदाता जीवन्मुक्तो न संशया एवं ध्यात्वा नन्यचित्तो मज्वज्रकवचं पठेत् मामेन पश्यन् पश्यन् सर्वत्र समया सह सञ्चरेत् दिगम्बरं भस्मसुगन्धं लेपनं चक्रं त्रिशूलं ढमरुं ददायुधं पद्मासनं योगिमुनीन्द्रवन्दितं दत्तेति नित्यं नित्यम् अधः पञ्चोपचारैः सम्पूज्यः पञ्चोपचारपूजा ॐ लम् पृथिवी तत्त्वात्मने श्रीदत्तात्रेयाय नमः गन्धं परिकल्पयामि ॐ हं आकाशतत्त्वात्मने श्रीदत्तात्रेयाय नमः पुष्पं परिकल्पयामि ॐ यं वायुतत्त्वात्मने श्रीदत्तात्रेयाय नमः धूपं परिकल्पयामि ॐ रं अग्नितत्त्वात्मने श्रीदत्तात्रेयाय नमः दीपं परिकल्पयामि ॐ वं अमृततत्त्वात्मने न श्रीदत्तात्रेयाय नमः नैवेद्यं परिकल्पयामि ॐ सं सर्वतत्त्वात्मने श्रीदत्तात्रेय नमः सर्वोपचारान् సమర్పయామి ఓం సమర్పయా ఓ శ్రీం క్లీం గ్లౌం క్లీ దాత్రేయాయ నమ ఈ శ్లోకాన్ని నూట ఎనిమిది సార్లు జపము చేయాలి కవచ కవచప్రారంభం ఓం దత్తాత్రేయ శిర पातु साहस्रेब्जेषु संस्थितः फालं पात्वा न सूयेयश्चन्द्रमण्डलमज्जगः कूचं मनोमयः पातु हं क्षं द्विदलपद्मभू ज्योतिर्वोक्षीनि पातु पातु शब्दात्मकः श्रुती नासिकां पातु गन्धात्मा मुखं पातु मां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलाव्र कपोलावत्रिभुः पातु पातु शेषं ममात्मा वेत् स्वरात्मा षोडसारब्जस्थितः स्वात्मावताद्गलं स्कन्दौ चन्द्रानुजः पातु भुजौ प्रातु कृतादिभू जत्रुणीसत्रुजित् पातु पातु वक्षः स्थलं हरिः द्वादसारपद्मगोमरुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोगाग्नः क्षिं पातु कृपानिधि दि। डकारादिपकारान्तदसरसरसीरुहे नाभिस्थले वद्धमानो नाभिं वह्नात्मकोऽवतु वह्नित्वमयो योगी रक्षण रक्षितात्मनि पूरकं कटिं कटिस्थब्रह्माण्डवासुदेवात्मको वतु त्वकारादिलकारान्तषट् षट्पत्राम्बुजबोधकः जलत्वमयो योगी स्वाधिष्ठानममावतु सिद्धासनसमासीनऊरुसिद्धेश्वरोऽवतु वादिश्यन्तचतुष्पर्श चतुष्पत्रशरोरुरुरुहनिबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रही पुष्टं च सर्वतः पातु भुजा जङ्घे पात्ववधूतेन्द्र पात्वङ्घ्रीति तावना सर्वाङ्गं पातु सर्वात्मरोमाण्यवधु केशवः चर्म चर्मचर्माम्बरपातु रक्तं भुक्तिरक्तं भक्तिप्रियोवतु मांसं मांसकारः पातु मज्जां मज्जात्मको भवतु अस्तीनि स्थिरतिः प्रायन्मेधां मेधां प्रपालयेत् शुक्रं शुकरं पातु चित् पातो मनो पातु दृढाकृती मनोबुद्धिमहङ्कारं हृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पातुीषः पातु ज्ञानीन्द्रियाण्यजः बन्धुन् बन्धुत्तमं बन्धुत्तमः पायच्छत्रुभ्यः पातु शत्रुजेत् गृहारामधनक्षेत्रपुत्रादीन् शङ्करोऽवतु भार्यां प्रकृतिवित्पातु पश्वादीन् पातु सारग्नभृत् प्राणान् पातु प्रधानाग्नो भक्ष्यादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकाः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यं विषहरः पातु पात्वाग्नें मुखात्मकात्मकः यं यं धर्मात्मकः पातु नैर्पथ्यं सर्ववैरिहृत् वराहः वा, पातु वारुण्यं वायुव्यं प्राणदोवतु कौबेर्यं दनदः पातु सान्यं महागुरुः ऊर्ध्वं पातु महासिद्ध पात्व दष्टजठाधरा रक्षाहीनन्तु यत् स्थानं रक्षत् मुनीश्वर मालामन्त्रजपहृदयादिन्यासः करण्यासा ॐ द्रां अङ्गुष्ठाभ्यां नमः ॐ द्रीं तर्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ ज्रैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठिकाभ्यां नमः ॐ द्रः करतलकरपृष्टाभ्यां नमः हृदयादिन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ द्रूं शिखायैव षट् ॐ द्रैं कवचाय हुं ॐ द्रौं नेत्रत्रयाय वौषट् ॐ ध्रं अस्त्राय फट् ॐ भूर्भुवसुरसुवरोमिति द्विग्विमोकः अधः पलश्रुतिः एतन्मे वज्रकवचं यः पटे शृणुयादपि वज्रकायश्चिरञ्जीवी दत्तात्रेयोहमब्रुवम् यागी भोगी महायोगी सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोवर्तते इत्युक्त्वान्तर्धते योगी दत्तात्रेयो दिगम्बर दलादनोऽपि तज्जप्त्वा जीवन्मुक्तसवार्तते भिल्लो दूरश्रवा तदानीं च श्रुतनां श्रुतवाणिदं सकृच्छवणमात्रेण वज्राङ्गो भवदप्यसौ इत्येतद्वज्रकवचं दत्तात्रेयस्य योगिनः श्रुत्वा शेषं शम्भुमुखात् पार्वती पार्वत्योवाच एतत्कवचमहत्यं वदविस्तरतो मम कुत्र केन कदा जाप्यं किं यज्ञाप्यं कथं कथम् उवाच शम्भुस्तत्सर्वं पार्वत्या विनियोदितं श्रीपरमेश्वरोवाच वाचृणु पार्वती वक्ष्यामि समाहितमनाविलम् धर्मार्धकाममोक्षाणां इदमेव हस्त्यस्वरर्थ हस्त्यस्वरथसाधाति सर्वैश्वर्यप्रदायकं पुत्रमित्रकलत्रादि सर्वसन्तोषसाधनं वेदशास्त्रादिविज्ञानं निधानं परमं नितत् सङ्गीतशास्त्रसाहित्यसकवित्वविधायकं बुद्धिविद्या स्मृतिप्रज्ञामतीप्रौढीप्रदायकं सर्वसन्तोषकरणं सर्वदुःखनिवारणं शत्रुसंहारकं शीघ्रं यश कीर्तिविवर्धनम् अष्टसङ्ख्यामहारोगासन्निपातस्त्रयोदश षण्णवच्चक्षिरोगाश्च रोगका अष्टादश तु कुष्ठानि गुल्मान्यष्टविधान्यपि अशीतिर्वातरोगाश्च चतुर्चत्वारिंशत्तुपैतिका विंशतिश्लेष्मरोगाश्च क्षयचातुर्दिकादयः मन्त्रयन्त्रकुयोगाद्याः कल्पतन्त्राद्रितन्त्रादिनिर्मिता ब्रह्मराक्षसनेतालकूष्माण्डादिगृहोद्भवा सङ्गजादेशकालस्तास्तापत्रयसमुत्थिता नवग्रहसमुद्भूतमहापातकसम्भवः सर्वे रोग प्रणश्यन्ति सहस्रावर्तना ध्रुवम् अयुतावृत्तिमात्रेण वन्द्यापुत्रवति अयुता अयुतद्वितया वृत्या यपमृत्युच्चय भवेत् आयुतत्रितययाच्छं प्रजायते सहस्रायुतदर्वा सर्वकार्याणि साधयेत् लक्षावृत्यकार्यसिद्धिर्भवेत्यव न संशय विषवृक्षस्य मामूलेषु तिष्ठन् वै दक्षिणामुखा कुरुते समात्रेण वैरिणं विकलेन्द्रियम् औदुम्बरतरोर्मूले वृद्धिकामेन जाप्यते श्रीकामी श्री तिन्त्रिणी शान्तिकर्मणि ओजस कामो स्त्री काम सहकारके नानार्दी तुलसी मूले गर्वगे सुतर्दि बिहि दनर्दि बिस्तु सुख क्षेत्रे पशु कामैस्तु गोष्टके बेवाले सर्व कामैस्तत्काले सर्व दर्शितम् नाभिमात्रजले स्थित्वा भानुमालोक्ययो जपेत् यद्देवा शास्त्रनादे शास्त्रा वा, वा सहस्रेण जयो भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रौ कवचं पठेत् ज्वरापस्मारकुष्ठादीतापज्वरनिवारणं यत्र यत्स्यात् स्थिरं यद्ध्यत् यत्र यत्स्यात् स्थिरं यद्ध प्रसन्नं तन्निवर्तते तेन तत्र हि जप्तव्यं ततः सिद्धिर्भवेध्रुवं इत्युक्तवान् शिवो गौर्यौ रहस्यं परमं शुभं यः पठेत् वज्रकवचं दत्तात्रेयसमु भवेत् एवं शिवेन कथितं हिमवत्सुतायै प्रोक्तं दलादमुनये त्रिसुतेन पूर्वं यः కోపి యులాశ్రుతి ఫలశ్రుతి వేదవ్యాస మహర్షి చే చెప్పబడిన శ్రీ దత్తాత్రేయ వజ్రకవచ పఠనం వలన కోరిన కోరికలు వెంటనే నెరవేరును వజ్రకవచము నిత్యము పారాయణ వలన దత్త మహాప్రభువుతో సమానుడవును इति श्रीरुद्रयमाले हिमवत्कण्ठे उमामहेश्वरसंवादे श्रीदत्तात्रेयवज्रकवचम्